नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये दशवर्षं यावत् मुख्यमन्त्रिणः श्री पिणराई विजयन् महोदयस्य सर्वकारस्य अन्त्यम् आवहन् UDF दलम् अधिकारसोपानम् आयाति स्म। 40+ विधानसभा मण्डलेषु UDF दलं 2+100 सभासनानि, LDF दलं 35 सभासनानि, BJP दलं 3 सभासदानि च अलभन्त। तमिळ्नाडु राज्ये विधानसभा मण्डलेषु चलच्चित्रतारस्य विजय್ महोदयस्य तमिळग वेट्रि कळगं TVM प्रथमनिर्वाचने एव अतिशक्तियुक्ते त्रिकोणमत्सरे 7+100 सभासनानि लब्ध्वा प्रथमस्थानम् अलङ्करोति स्म। MK स्टालिन् महोदयस्य DMK दलं द्वितीयस्थानं, AIDMK तृतीयस्थानं च अलभत। पूर्वमुख्यमन्त्री श्री MK स्टालिन् महोदयः कोळत्तूर् विधानसभामण्डले 900 मतेन पराजितवान् च। आसां राज्ये तृतीयवारमपि भाजपा दलम् अधिकारपदम् आरुरोह। 26+100 सभासनानि लब्ध्वा एव ईदृश ऐतिहासिक विजयं भाजपा संघः अलभत। पश्चिमबंगाल देशे अपि भाजपा दलं 6+200 सभासनानि, तृणमूल दलं 81 सभासनानि च अलभन्त। पूर्वमुख्यमन्त्री श्रीमती ममता बानर्जी महोदया भवानीपुर मण्डले पराजितवती। केन्द्रशासनप्रदेशे पोण्डिचेरी मण्डले द्वितीयवारमपि NR कांग्रेस BJP दलम् अधिकारपदम् आरुरोह। वर्तमानमुख्यमन्त्री श्री N रङ्गस्वामी स्वस्य मण्डले उत्तमा प्रस्तुतिः एव प्राकटयत्। अभिनन्दनानि। धन्यवादः।